हरिः ॐ श्रीनारायणकवचं राजोवाच येन गुप्तः सहस्राक्षः सवाहानरिसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्यं बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा येन गुप्तो जयन् रुथे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माहं तदिहैकमनाश्रुणु श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते पादयोर्जानुनोरूर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यात् ओङ्कारादीनि विन्यसेत् ॐ नमो नारायणेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादि अङ्गुल्यं गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनी षकारन्तु भ्रुवोर्मध्ये नकारं शिखयान्यसेत् वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सर्गं षडन्तं तत् सर्वदिक्षुविनिर्दिशेत् ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत् ध्येयं विद्या तेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपाशान्दधानोष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनोव्यात् त्रिविक्रमसोऽवतु विश्वरूपः दुर्गेष्वटव्यादिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्न्यपतं गर्भाः लक्षत्त्व सौमेध्वनि यज्ञकल्पः स्वदम श्रयोनीत धरोवराः रामोद्रीकूटेश्वथविप्रवासे सलक्ष्मणो व्याद् भरताग्रजो मां मामुग्र धर्मा दखिलात् प्रमादान नारायणः पातु नरश्चहासात् दत्तत्वयोगादद योगनाथः पायाद् गुणेश कपिल सनत्कुमारोऽवतु कामदेवात् हयानो मां देव हेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्षभो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तात् बलोगणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमवात्त वेणुः नारायणः प्राह्ण उदात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोऽग्रधन्वा सायन्त्रिधामावतु माधवो मां दोषे हृषी केश उदात्थरात्रे निशीध एको वतु पद्मनाभः श्रीवत्सधामा पररात्रैशः प्रत्यूषईशोऽसिधरो जनर्दनः दामोदरा व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धि दन्दध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितः प्रयासि भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रपिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानिकम्पन् त्वं तिग्मधारासि मम छिन्दि छिन्दि चक्षूंषि विषा मघोनाम हर पापचुषा नोभ ग्रहेभ्यो भूतुभ्यो नृभ्य सरी सृपेभ्यो दंभ्यो भूतेभ्यो घेभ्य सर्वाण्येता भगवन्नामस्त्रकीर्तना संक्ष सद ये मे शेय प्रतीपका गरुडो भगवान्स्तोत्रस्तोभश्चन्दो मयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्य वाहनम् सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुधिन्द्रियमनः प्राणान् पान्तु यथा <laughs> हि भगवानेव वस्तुतः सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवा यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्ति स्वमामयया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैस्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्षदिक्षूर्ध्वमतः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसायेनत् अंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात्स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौचित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थीन्यादाय विस्मितः प्राप्य प्राच्यां सरस्वत्यां स्नात्वा धामस्वमन्वगात् य इदं शृणुयात्काले योधारयति चदृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् श्रीशुक उवाच एतां विद्यामधिगतो विश्वरूपाच्चतक्रतुः त्रैलोक्यलक्ष्मीम्बुभुजे विनिर्जित्य मृधे सुरान् इति श्रीनारायणकवचम् सम्पूर्णम्